ओं नमो नारसिंहाय नमः। मार्कण्डेय उवाच नारायणं सहस्राक्षं पद्मनाभं पुरातनम् प्रणतोऽस्मि हृषीकेशं किं मे मृत्युः करिष्यति। गोविन्दं पुण्डरीकाक्षमनन्तम् अजमव्ययम् केशवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वासुदेवं जगद्योनिं भानुवर्णमतीन्द्रियं दामोदरं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। शङ्खचक्रधरं देवं छन्नरूपिणमव्ययम् अधोक्षजं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। वाराहं वामनं विष्णुं नरसिंहं जनार्दनं माधवं च प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। पुरुषं पुष्करं पुण्यं क्षेमबीजं जगत्पतिं लोकनाथं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। भूतात्मानं महात्मानं जगद्योनिमयोनिजं भूतात्मानं महात्मानं जगद्योनिमयोनिजं विश्वरूपं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। सहस्रशिरसं देवं व्यक्ताव्यक्तं सनातनं महायोगं प्रपन्नोऽस्मि किं मे मृत्युः करिष्यति। इत्युदीरितमाकन्यस्तोत्रं तस्य महात्मनः अपयातस्ततो मृत्युर्विष्णुदूतैश्च पीडितः इति तेन जितो मृत्युर्मार्कण्डेयेन धीमता। प्रसन्ने पुण्डरीकाक्षे नृसिंहे नास्ति दुर्लभम् मृत्युञ्जयमिदं पुण्यं मृत्युप्रशमनं शुभम्। मार्कण्डेयहितार्थाय स्वयं विष्णुरुवाचः ययिदं पठते भक्त्या त्रिकालं नियतः शुचिः नाकाले तस्य मृत्युः स्यान्नरस्याच्युतचेतसः। हृत्पद्ममध्ये पुरुषं पुराणं नारायणं शाश्वतमादिदेवम् संचिन्त्य सूर्यादपि राजमानं मृत्युं स योगी जितवांस्तदैव। ॐ नमो नारसिंहाय नमः।